ऋणहर्ता गणेश स्तोत्रम्। ॐ अस्य श्री ऋणहरणकर्तृगणपति स्तोत्रमन्त्रस्य सदा शिवऋषिः अनुष्टुप् छन्दः श्री ऋणहरणकर्तृगणपतिर्देवता ग्लौं बीजं गह शक्ति गौं कीलकं मम सकल ऋणनाशने जपि विनियोगं। द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवम्। श्रेष्ठयादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धैः सदैव पार्वती पुत्रं ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वती पुत्रं ऋणनाशं करोतु मे। हिरण्यकश्यपादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्र ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथ प्रपूजितः सदैव पार्वती पुत्र ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्र ऋणनाशं करोतु मे। भास्करेण गणेशस्तु पूजितश्च विसिद्धये सदैव पार्वती पुत्र ऋणनाशं करोतु मे। शशिनां कान्तिसिद्धयर्थं पूजितो गणनायकः सदैव पार्वती पुत्र ऋणनाशं करोतु मे। पालनाय च तपसा विश्वामित्रेण पूजितः सदैव पार्वती पुत्रं ऋणनाशं करोतु मे। इदं त्वं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेर समतां व्रजेत्। कृष्णयामलतन्त्रे उमामहेश्वर संवादे ऋणहर्ता गणेश स्तोत्रं सम्पूर्णम्। ॐ अस्य श्री ऋणहरणकर्तृगणपति स्तोत्रमन्त्रस्य सदा शिवऋषिः अनुष्टुप् छन्दः श्री ऋणहरणकर्तृगणपतिर्देवता ग्लौं बीजं गह शक्ति गौं कीलकं मम सकल ऋणनाशने जपि विनियोगं। सिन्दूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवम्। श्रेष्ठयादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धैः सदैव पार्वती पुत्रं ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वती पुत्रं ऋणनाशं करोतु मे। हिरण्यकश्यपादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्र ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथ प्रपूजितः सदैव पार्वती पुत्र ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्र ऋणनाशं करोतु मे। भास्करेण गणेशस्तु पूजितश्च विसिद्धये सदैव पार्वती पुत्र ऋणनाशं करोतु मे। शशिनां कान्तिसिद्धयर्थं पूजितो गणनायकः सदैव पार्वती पुत्र ऋणनाशं करोतु मे। पालनाय च तपसा विश्वामित्रेण पूजितः सदैव पार्वती पुत्रं ऋणनाशं करोतु मे। इदं त्वं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेर समतां व्रजेत्। कृष्णयामलतन्त्रे उमामहेश्वर संवादे ऋणहर्ता गणेश स्तोत्रं सम्पूर्णम्। ॐ अस्य श्री ऋणहरणकर्तृगणपति स्तोत्रमन्त्रस्य सदा शिवऋषिः अनुष्टुप् छन्दः श्री ऋणहरणकर्तृगणपतिर्देवता ग्लौं बीजं गह शक्ति गौं कीलकं मम सकल ऋणनाशने जपि विनियोगं। सिन्दूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं। ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवम्। श्रेष्ठयादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धैः सदैव पार्वती पुत्रं ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वती पुत्रं ऋणनाशं करोतु मे। हिरण्यकश्यपादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्र ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथ प्रपूजितः सदैव पार्वती पुत्र ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्र ऋणनाशं करोतु मे। भास्करेण गणेशस्तु पूजितश्च विसिद्धये सदैव पार्वती पुत्र ऋणनाशं करोतु मे। शशिनां कान्तिसिद्धयर्थं पूजितो गणनायकः सदैव पार्वती पुत्र ऋणनाशं करोतु मे। पालनाय च तपसा विश्वामित्रेण पूजितः सदैव पार्वती पुत्रं ऋणनाशं करोतु मे। इदं त्वं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेर समतां व्रजेत्। कृष्णयामलतन्त्रे उमामहेश्वर संवादे ऋणहर्ता गणेश स्तोत्रं सम्पूर्णम्। ॐ अस्य श्री ऋणहरणकर्तृगणपति स्तोत्रमन्त्रस्य सदा शिवऋषिः अनुष्टुप् छन्दः श्री ऋणहरणकर्तृगणपतिर्देवता ग्लौं बीजं गह शक्ति गौं कीलकं मम सकल ऋणनाशने जपे विनियोग। सिन्दूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवम्। श्रेष्ठयादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धैः सदैव पार्वती पुत्रं ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वती पुत्रं ऋणनाशं करोतु मे। हिरण्यकश्यपादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्र ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथ प्रपूजितः सदैव पार्वती पुत्र ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्र ऋणनाशं करोतु मे। भास्करेण गणेशस्तु पूजितश्च विसिद्धये सदैव पार्वती पुत्र ऋणनाशं करोतु मे। शशिनां कान्तिसिद्धयर्थं पूजितो गणनायकः सदैव पार्वती पुत्र ऋणनाशं करोतु मे। पालनाय च तपसा विश्वामित्रेण पूजितः सदैव पार्वती पुत्रं ऋणनाशं करोतु मे। इदं त्वं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेर समतां व्रजेत्। कृष्णयामलतन्त्रे उमामहेश्वर संवादे ऋणहर्ता गणेश स्तोत्रं सम्पूर्णम्। ॐ अस्य श्री ऋणहरणकर्तृगणपति स्तोत्रमन्त्रस्य सदा शिवऋषिः अनुष्टुप् छन्दः श्री ऋणहरणकर्तृगणपतिर्देवता ग्लौं बीजं गह शक्ति गौं कीलकं मम सकल ऋणनाशने जपे विनियोग। सिन्दूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवम्। श्रेष्ठयादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धैः सदैव पार्वती पुत्रं ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वती पुत्रं ऋणनाशं करोतु मे। हिरण्यकश्यपादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथ प्रपूजितः सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। भास्करेण गणेशस्तु पूजितश्च विसिद्धये सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। शशिनां कान्तिसिद्धयर्थं पूजितो गणनायकः सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। पालनाय च तपसा विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रं ऋणनाशं करोतु मे। इदं त्वं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेर समतां व्रजेत्। कृष्णयामलतन्त्रे उमामहेश्वर संवादे ऋणहर्ता गणेश स्तोत्रं सम्पूर्णम्। ॐ अस्य श्री ऋणहरणकर्तृगणपति स्तोत्रमन्त्रस्य सदा शिवऋषिः अनुष्टुप् छन्दः श्री ऋणहरणकर्तृगणपतिर्देवता ग्लौं बीजं गह शक्ति गौं कीलकं मम सकल ऋणनाशने जपि विनियोग। सिन्दूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवम्। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धैः सदैव पार्वतीपुत्रं ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रं ऋणनाशं करोतु मे। हिरण्यकश्यपादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथ प्रपूजितः सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। भास्करेण गणेशस्तु पूजितश्च विसिद्धये सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। शशिनां कान्तिसिद्धयर्थं पूजितो गणनायकः सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। पालनाय च तपसा विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रं ऋणनाशं करोतु मे। इदं त्वं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेर समतां व्रजेत्। कृष्णयामलतन्त्रे उमामहेश्वर संवादे ऋणहर्ता गणेश स्तोत्रं सम्पूर्णम्। ॐ अस्य श्री ऋणहरणकर्तृगणपति स्तोत्रमन्त्रस्य सदा शिवऋषिः अनुष्टुप् छन्दः श्री ऋणहरणकर्तृगणपतिर्देवता ग्लौं बीजं गह शक्ति गौं कीलकं मम सकल ऋणनाशने जपि विनियोग। सिन्दूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवम्। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धैः सदैव पार्वतीपुत्रं ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रं ऋणनाशं करोतु मे। हिरण्यकश्यपादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथ प्रपूजितः सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। भास्करेण गणेशस्तु पूजितश्च विसिद्धये सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। शशिनां कान्तिसिद्धयर्थं पूजितो गणनायकः सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। पालनाय च तपसा विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रं ऋणनाशं करोतु मे। इदं त्वं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेर समतां व्रजेत्। कृष्णयामलतन्त्रे उमामहेश्वर संवादे ऋणहर्ता गणेश स्तोत्रं सम्पूर्णम्।